श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तात्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहरिन् सुकीर्ते घोरात् कष्टारुद्धरात्मान् नमस्ते त्वं नो माता त्वं पितास्तव दिवस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं त्वं सर्वस्त्वं नो प्रभो विश्वमूर्ते पापं पापं व्याधिमादिञ्च दैन्यं भीतिं क्लेशं त्वं हराशत् प्रदन्यम् त्रातारण्यो वीक्षयेशास्त्रजूर्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तोरेव त्वं शरण्यो कर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् धर्मे प्रीतिं सन्मतिं देव भक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं साखिलानन्दमूर्ते घोरात् कष्टारुद्धरात्मान् नमस्ते श्लोकपञ्चकमेकद्यो लोकमङ्गलवर्धनम् अत्रिपुत्रो महातेजो दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते अनुसूयातृसम्भूतो दत्तात्रेयो दिगम्बरः समर्थगामिस्वभक्तानाम् कार्यमभिघ्नमीश द्राक्षिद्धिमायातममाखिलेषु पापत्रयं मे हरसन्मतीषु पापत्रयं मे हरशान्तिषु नर्मदे हरसम्भूते हरलिङ्गार्चनाद्रते हरलिङ्गार्चनतटे जयाङ्गं नर्मदे हरौ ओ